श्री गणेश पंचरत् श्री शंकराचार्य विरचिता मुदाकमक सद विमुक्ति साधक कलाधरा वसिलोकक्षक अनायकनायक विनाशिव नताशुभाशुनाशक नमा विनायक नताशुभाशोनाशकं न ना मामितं विनायकं न तेतरातिभीकरं न बोदितार्कभास्वरं न मत्सुरारिनिर्जरं न ताधिकपदुद्धरं सुरेश्वरं निधीश्वरं गजेश्वरं गणेश्वरं महेश्वरं तमाश्रये परात्परं निरन्तरम् समस्तलोकशङ्करं निरस्तदैत्यकुञ्जरं धरे तरोदरं वरं वरे कृपाकरं क्षमाकरं मुदाकरं यशस्करम् मनस्करा नमस्कृतां नमस्करोमि भास्वरम् अकिञ्चनार्तिमार्जनं चिरन्तनोक्तिभाजनं पुरारि पूर्वनन्दनं सुरारिगर्वचर्वणं प्रपञ्चनाशभीषणं धनञ्जयादिभूषणं कपोलदानवा भजे पुराणवारणम् नितान्तकान्तदन्तकान्तिमन्तकान्तकात्मजम् अचिन्त्यरूपमन्तहीनमन्तराय कृन्तनं हृदन्तरे निरन्तरं वसन्त मेकदं तमेव तं विचिन्तयामि सन्ततं महागणेशपञ्चरत्नमादरेण योन्महं प्रजल्पति प्रभातके हृदि स्मरन् गणेश्वरम् अरोघतामदोषतां सुसाहितिं सुपुत्रताम् समातायुरष्टभूतिमभ्योंोपैते शोचिरा समातायुरष्टभूतिमभ्योपैते शोचिरा